કરવાનું ફૂલ અને ચોખા પકડી રાખો. કુંડની પેલી પાળી ભગવાન વિષ્ણુનું ધ્યાન ધરવાનું. મંગલમ ભગવાન વિષ્ણુ મંગલમ ગરુડધ્વજ મંગલમ પુંડરીકાક્ષ. પગે લાગો. ચલો ફરી વાર ફૂલ અને ચોખા. ઓમ પ્રસ્થાદ વિષ્ણુ માતા સ્વરૂપ છો વેનયાવા ओम ह्रीं नमः स्वाहा। ओम ह्रीं नमः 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 Om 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 ह्रीं नमः स्वाहा। नमः स्वाहा। Om ह्रीं नमः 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 स्वाहा। दर्शन करें मोबाइल का विचार नमः Om ह्रीं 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 नमः। जगत्तर्दन्तरात्मनं तदेति ज्ञातवान् भद्रकाले भगवान्तरेतानृपा देवी देवशरीरे विजो जगत्त्रयीते बेजना समण प्रकाशनी पार्वती दियो जमणो पग नारियल में चोटले तुम्हारी हमें करना को ओम जय जय मार्कंडे पुराणे सावरण गुणमंत्रे देवी मातुमेश प्रादेस्ततेन नाम चतुर्थ अध्याय सगदम आरवणमस्तु नमः चंडिकाये नमः स्वाहा। जय हो माड़ी राते मनो हाथ डाली અને શ્રીફળ ઓમ કરાવી દિયો। બોલીએ ચામુંડા માત કી જય। यार मात की जय। तृतीयम
चंद्रघंटे कुसुमांडे चतुर्भुगमंचमं स्कंदमाटे अष्टमगात्यायनति सप्तमं कालरात्रि माघवरेति चाष्टमं नवमं सिद्धिदात्री नवदुर्गा प्रकीर्तितम्